वंशी विभूषितकरान्नवनीरदा वा पिताम्बरादरुणबिम्बफला ेन्दुसुन्दरमुखादरविन्दनेत्रा कृष्णात् परं किमपि तत्त्वमहं न जाने नारा नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरये सच्चिदानन्दरूपाय विश्वोत्पत्यादिहे तवे तापत्रयविनाशाय श्रीकृष्णाय वयम् यं प्रव्रजन्तमनुपेतमपेतकूद्यम् त्वे पायनो विरकातर आजुहाव ति तन्मयतया तरवोऽभिनेदो तं सर्वभूतहृदयन्मुनिमानतोऽस्मि अज्ञानद्वान्तविद्वंस कोटिसूर्यशमप्रभ सूताख्याहि कथासारं मम कर्णरसायनम् भक्तिज्ञानविरागाप्तो विवेको वर्धते मान, माया मोह निरासश्च वैष्णवै कथम् एतस्मात् अपरं किञ्चित् मनः शुद्ध्यै न विद्यते प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम् लघुन्यन्यानि जातानि गौरवेन न तदा ऋषिगणा सर्वे विस्मयं परमं ययुः मेनि रे भगवदरूपं शास्त्रं भागवतं कलौ एकदा हि विशालाया चत्वार मला, सत्सङ्गार्थं समायाता ददृशोस्तत्र नारदम् कथं ब्रह्म नदीनमुक कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र पुष्करं च प्रयागं च काशीं गोदावरीं सता हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाणयितस्ततः प्रभुतागे शालको बुद्धिदायक विक्रयिनो लोबात् दम्पतीनां च कल्पनम् तत्राश्चर्यं मया दृष्टम् श्रूयतां तन्मुनीश्वर एका तु तरुणी तत्र निषण्णाखिन्नमानसा भो वो सादो क्षणं तिष्ठ मच्छिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहरं परम् अहं भक्ति इति ख्याता इमौमे तनयो मतौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ कालयोगेन जर्जरौ इदं सानं परित्यज्य विदेशं गम्यते मया ज्ञानं प्रबुद्धतां शीघ्रं रे वैराग्य प्रबुद्धतां वेद वेदांत घोषैश्च गीता पाठैर्मोहरमोहू व्योमवाणी तदैवा भुल् मारुषे मिति उद्यमा सफलस्तेम भविष्यति न संशया मूकीभूतास्तथा भूतास कियन्तस्तु पलायितः हुण् गेले मा चिन्तां कुरु देवर्षे हर्षं चित्ते समाव माव उपाय साध्योत्र वर्तते पूर्व एवही श्रीमद्भागवतालाप स तु गीतशुकादिभिः तु तटमानन्दनामकम् भृगुर्वशिष्टश्च वनश्च गौतमो मेधातिथिरदेवलदेवरातौ रामस्ततागादिसुतश्च शाकलो मृकण्डोपुत्रा त्रिज पिप्पलादः सदा सेव्या सदा सेव्या श्रीमद्भागवती कथा यस्याश्रवणमात्रे न समाश्रये अश्वमेधसहस वाजपेय शुकशास्त्रकला कला नाहती षोडशी श्लोकाध श्लोक पाद वागवतोद्भव वा पटस्व स्वमुखेन वा यदिछसी परांगती हेमसिंहयुत चैत वैष्णवाय च कृष्णेन सह सहाय्यं पुमा लभते ध्रुवम् दुर्लभैव कथा लोके श्रीमद्भागवतोद्भवः कोटि जन्म समुत्तेन पुण्य नैवत् उपलब्धते भक्ति सुतौ तौ तरुणौ गृहीत्वा प्रेमय करुणास साविरासीत श्री कृष्ण गोविंद हरे मुरारे नाथेति नामानि मुहुर्वदन्ति ये मानवा पापकृतस्तु सर्वदा सदा दुराचाररताविवार्गगा क्रोधाग्निदग्धा कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासं पुरातनम् यस्याश्रवणमात्रेण पापहानि प्रजायते लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया कथं रोदिषि का ते चिन्ता बलीयसी वद त्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं किं ब्रवीमि ऋषे दुःखं पूर्वपापेन सञ्चितं मदीयः पूर्वजास्तोऽयं कवोष्णामुपभुञ्जते मुञ्चाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गति विवेक तु सद्य त्यज संसार वासना त्यज संसार वासना सप्त जन्मावली तव तो पुत्र नैव दैवात घाटी व्रजेत ग्रामे पलायत गर्भिणी कथम पलबक्षेन गर्भस्यात् गर्भेणो दर वृद्धिता स्वल्पभक्षम् ततो शक्तिर्गृहकार्यम् कथं भवेत् देस्ति मांस रुदिरेऽभिमतिं त्यज त्वम् जायासुतादिषु सदा ममतामिमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठम् वैराग्यरागरसिको भवभक्तिनिष्ठः धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णा अन्यस्य दोषगुणचिन्तनमाशु भूत्वा सेवाकथा रसमहो नितरां पिबध्वं सेवाकथा नितरा तप्ताङ्गारसमूहाश्च तन्मुखे हि अग्निज्वालाति अग्निज्वालातिदुःखेन व्याकुलो निधनं गतः अहं भ्राता त्वदीयोऽस्मि दुन्दुकारीति नामत दिव्यरूपधरो जातः तुलसीदाममण्डितः पीतवासा घनश्यामो मुकुट मुकुटी कुण्डलान्विता अत्रैव भवसन्ति श्रोतारो मम निर्मला आनितानि विमानानि न तेषां युगपत् विवाहे यादृशं वित्तं तादृशं परिकल्पयेत् देशे देशे तथा वार्ता वाताप्रेष्या प्रयत्नतः भविष्य कथा अत्र अर्गंत कुटुंबी स्त्री यदि ते पंडिता शूक प्रबोधज्ञास्त्रविशार विशारद मद अज्ञानं विनाशय निकुंज में वीराजे घन श्याम राधे राधे कुंज में वीराजे घन श्याम राधे राधे कुंज में वीराजे घन श्याम राधे राधे कुंज में वीराजे घनश्याम राधे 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 य मे मीराजे घन राधे रामे राजे घन श्याम राधे रामे मीराजे घन श्याम राधे रालधारी तरल गति तया चो दांस्यधारी वीणाधारी सुरर्षीश्वर कुशलतया राग भूत। इन्द्रोवाद मृदङ्गम् जय जय सुकरा कीर्तनेते कुमारा यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव यं सदा परिभवग्नमभीष्टतोऽहम् तीर्थास्पदं शिवविरिन् चिनुतं शरण्यम् भृत्यार्तियं प्रणतपालभवा तम्, वन्दे महापुरुषते चरणरविन्दम् वंशी नवनीरदा मरादरुणबिम्बफलाधरोषा पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रा कृष्णात् परन् किमपि तत् महं न जाने नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरये अलङ्कारपुनीरम्यसिंहासनस्तं पदाम्बोजते रदिक्प्रदेशम् विधीन्द्रादिदेवै सदा स्तुयवानम् समाधिस्थमूर्तिं भजे नानदेवम् जय जय श्रीराधारमण जय जय नवल किशोर जय गोपीचितचोरप्रभो जय जय मा कनचोर वनविहरिरालिलकी जय श्रीमद्भागवत की जय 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 श्रीराधेश श्री जन्माद्यस्य यतोऽन्वयादितरत चार्थेष्वभिज्ञास्वरा तेने ब्रह्मरुदाय आदिकवये मुह्यन्ति यसूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तगुहकम् सत्यं परं धीमहि धर्मः प्रोजितकैतवोऽत्र परमो निर्मत्सराना वेद्यं य वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा सद्योरुद्यवरुध्यतेऽत्र शुश्रूषुभिस्तत्क्षणा निगमकल्पतरोर्गलितम् फलम् शुकमुखादमृत पिबत भगवतं रसमालयम् मुहुरभु सि भु विभाका नैमीषे निष क्षेत्री ऋषय शौनका दया सत्रम स्वर्गाय लोकाय सहस्र सममासतः किं श्रेयः स्वावतार स्वावतारप्रयोजनम् किं कर्म केवताराश्च धर्मः कं शरणं गतः यं प्रव्रजन्तमनुपेतमपेतकृत्यम् द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तर्वो विनेदू तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिल श्रुतिसारमेकम् अध्यात्मदीपमतिरिषतां तमोन्दम् तम। संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुम् नाम सबए पुंसाम परो धर्मो यतो भक्तिरा दोक्षाजे अहय तू तो क्या प्रतिहता ययात्मा संप्रसीदति अली कस्मिन युगे प्रवतेम स्थाने केन हेतुना द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातपराशरा योगी वासव्यां कलया हरिः देवदत्तामी वीणां देवदत्तामी स्वरब्रह्मा विभूषिता मूर्छयित्वा हरि कथा गायमानश्च राम्यहं गायमानश्च राम्यहं देवदतामि ीनां देवदत्ताम् ब्रह्मनद्यां सरस्वत्याम् आश्रमः पश्चिमे तटे शम्याप्राश इति प्रोक्त ऋषीणां सत्रवर्धनम् अहो बकीयं स्तनकालकूटम् जिगांसया पाय लेभे गतिं धातृचितां ततोऽन्यम् कं दयालुं शरणं व्रजेम कं वा दयालुं शरणं व्रजेम